जय श्रीकृष्ण वसुदेवं सुतं देवं कंसचारुन्मर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरु योगेशं सच्चिदानन्दं वासुदेवं वज्रप्रियं धर्मसंस्थापकं वीरं कृष्णं वन्दे जगद्गुरु ॐ श्री परमात्मने नमः श्रीमद्भगवद्गीता अथ द्वादशो अध्यायः अर्जुन उवाच एवं सततयुक्तायै वक् तस्त्वां पर्युपासते एचा पक्षरं ये चापक्षरं व्यक्न् तेषां के योगवित्तमहा श्रीभगवान् उवाचः मय्यावेश्य मनोयेमान् नित्ययुक्ता उपासते श्रद्धया पर्योपेतास ते मे युक्ततमा मताः ये त्वम् अक्ष ए त्वं क्षरं निर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्य च कुटस्थलं चलन् ध्रुवं सन्नियमेन्द्रियग्रामं सर्वत्र समबुद्धयः ये ते प्राप्तु प्राप्नुवन्ति मामेव सर्वभूतहिते रताः कलेशो तरस्ते श्याम अव्यक्ता सक्त गति दुर्गन देह वद्रि व्याप्यते ये तु सर्वाणि कर्माणि मय संयस्य मत अनन्येनेव योगेन मानद्या यन्त उपासते तेषाम् अहं समुद्रधर्ता मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मया वेसितचेतसाम् मय्येव मन आदस्त्व मयि बुद्धिन् निवेशय निवसिष्यसि मय्येव अत उद्वन् न संशय अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामी छातुंधनं जयं अभ्यासेप्य समर्थो समर्थोसि मत परमो भव मध अर्थम् पी कर्माणि कुरुवन् सिद्धिं वाप्यसि अथेत दफ्या कर्तुं मध्योग आश्रित सर्वकर्मफलत्यागन् ततः कुरु यतात्मवान् श्रेयो हि ज्ञानव्यासाय ज्ञानाद् ज्ञानौ विशेष्यते ज्ञानात् कर्म फलत्यागस् त्यागान्ति अनन् शान्तिरनन्तरम् अदृष्टा सर्वभूतानां मैत्रकरुण एव च निर्ममो निरहङ्कारस् समदुःखसुखक्षमी सन्तुष्ट संतुष्ट सतत सतत योगी यतात्मा दृढ़ दृढ़ निश्चय मय्यर्पित मनोबुद्धि यो मद भक्त समय भक्त समय प्रिय दृजते लोको लोकानो दृजते च यः हर्षामर्षभयोद्रे गेर्मुक्तो यश च मे प्रियः अनपेक्ष स शुचिदक्ष उदासीनो कतव्यतः सर्व आरम्भपरित्यागी यो मद भक्त स प्रिय यो न ऋष्य न दृष्टि न शोचति न काक्षति शुभाशुभ परित्यागी भक्ति मान्य सब में प्रिय च मित्रे च चा। तथा मनपम शुख दुखेशु सम विवर्जि तु्यनिंदास्तुतिर्मौनी संतुष्ट कचित अनकेत स्थिरमतीर्भ मे पियो प्रियो नर ये तो दम्यामृतमीद यथोक्त प्युपासते श्रद्धा मरमा भक्ता वमे प्रिय तत्सदी श्रीमद्भगवीतासु उपनिषत् ब्रह्म विद्यायै योगशास्त्रे श्री अर्जुन संवादे भक्ति योगो नाम द्रादशोध्ययः ओम श्री कृष्णम अस्तु जैसे कृष्ण दीदी